नमस्कारः मित्राणि। ह्यस्तनदिने वयं रामशब्दस्य 21 रूपाणाम् अभ्यासं कृतवन्तः। अद्य वयं स्त्रीलिङ्गे सीताशब्दस्य, नपुंसकलिङ्गे ज्ञानशब्दस्य रूपाणाम् अभ्यासं कुर्मः। आकारान्तः स्त्रीलिङ्गः सीताशब्दः। सीता सीते सीताः सीतां सीते सीताः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु हे सीते हे सीते हे सीताः। एवं माला शाला लता भाषा छाया रमा क्षमा इत्यादीनां शब्दानां रूपाणि भवन्ति। अकारान्तः नपुंसकलिङ्गः ज्ञानशब्दः। ज्ञानं ज्ञाने ज्ञानानि ज्ञानं ज्ञाने ज्ञानानि ज्ञानेन ज्ञानाभ्यां ज्ञानैः ज्ञानाय ज्ञानाभ्यां ज्ञानेभ्यः ज्ञानात् ज्ञानाभ्यां ज्ञानेभ्यः ज्ञानस्य ज्ञानयोः ज्ञानानां ज्ञाने ज्ञानयोः ज्ञानेषु हे ज्ञान हे ज्ञाने हे ज्ञानानि। एवं पुष्पं फलं पुस्तकं मित्रं जलं मुखं द्वारं वातायनं पत्रम् इत्यादीनां शब्दानां रूपाणि अपि भवन्ति। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।